मम न भजनशक्तिः पादयोस्तेन भक्तिः न च विषयविरक्तिः ध्यानयोगेन सक्तिः इति मनसि सदाहं चिन्तयन्नाद्यशक्ते रुचिरवचनपुष्पैः अर्चनं सञ्चिनोमि व्याप्तं हाटकविग्रहैर्जलचरैः आरूढदेवव्रजैः पोतैराकुलितान्तरं मणिधरैः भूमिधरैर्भूषितम् आरक्तामृतसिन्धुमुद्धुरचलद्वीचीचयव्याकुलं व्योमानं परिचिन्त्य सन्ततम् अहो चेतः कृतार्थी भव तस्मिन्नुज्ज्वलरत्नजालविलसत्कान्तिच्छटाभिस्फुटम् कुर्वाणं वियदिन्द्रचापनिचयैः आच्छादितं सर्वतः उच्चैः शृङ्गनिषण्णदिव्यवनिता वृन्दाननप्रोल्लसद्गीताकर्णननिश्चलाखिलमृगं द्विपन्नमस्कुर्महे जातीचम्पकपाटलादिसुमनः सौरभ्यसम्भावितम् ह्रीङ्कारध्वनिकण्ठकोकिलकुः प्रोल्लासिचूतद्रुमम् आविर्भूतसुगन्धिचन्दनवनं दृष्टिप्रियन्नन्दनं चञ्चच्चञ्चलचञ्चरीकचटुलं चेतश्चिरञ्चिन्तय परिपतितपरागैः पाटलक्षोणिभागः विकसितकुसुमौघैः पीतचन्द्रार्करश्मिः अलिशुकपिकराजी कूजितैः श्रोत्रहारी स्फुरतु हृदि मदीये नूनमुद्यानराजः रम्यद्वारपुरप्रचारतमसां संहारकारिप्रभस्फूर्जत्तोरणभारहारकमहाविस्तारहारद्युते क्षोणीमण्डलहेमहारविलसत्संसारपारप्रदप्रोद्यद्भक्तमनोविहारकनकप्राकारतुभ्यं नमः उद्यत्कान्तिकलापकल्पितनभस्फूर्जद्वितानप्रभः सत्कृष्णागरुधूपवासितवियत्काष्ठान्तरे विश्रुतः सेवायातसमस्तदैवतगणैः आसेव्यमानो निशम् सोऽयं श्रीमणिमण्डपो नवरतं मच्चेतसि द्योतताम् क्वापि प्रोद्भटपद्मरागकिरणव्रातेन सन्ध्यायितं कुत्रापि स्फुटविस्फुरन्मरकतद्युत्यातमिस्रायितम् मध्यालम्बिविशालमौक्तिकरुचा ज्योत्स्नायितं कुत्रचित् मातः श्रीमणिमन्दिरं तव सदा वन्दामहे सुन्दरम् उत्तुङ्गालयविस्फुरन्मरकतत्प्रोद्यत्प्रभामण्डलान्यालोक्याङ्कुरितोत्सवैर्नवतृणाङ्कीर्णस्थलीशङ्कया नीतो वाजिभिरुत्पथं बतरथः सूतेन तिग्मद्युतेः वल्गावल्गितहस्तमस्तशिखरं कष्टैरितः प्राप्यते मणिसदनसमुद्यत्कान्तिधारानुरक्ते वियति चरमसन्ध्या शङ्किनो भानुरथ्याः शिथिलितगतकुप्यत्सूतहुङ्कारनादैः कथमपि मणिगेहात् उच्चकैरुच्चलन्ति।
भक्त्या किन्नु समर्पितानि बहुधा रत्नानि पाथोऽधिना किं वारोहणपर्वतेन सदनयैर्विश्वकर्मा करोत् आज्ञातं गिरिजे कटाक्षकलया नूनं त्वया तोषिते शम्भौ नृत्यति नागराजफणिना कीर्णामणिश्रेणयः विदूरमुक्तवाहनैर्विनम्रमौलिमण्डलैः निबद्धहस्तसम्पुटैः प्रयत्नसंयतेन्द्रियैः विरिञ्चि विष्णुशङ्करादिभिर्मुदा तवाम्बिके प्रतीक्षमाणनिर्गमो विभाति रत्नमण्डपः ध्वनन्मृदङ्गकाहलः प्रगीतकिन्नरीगणः प्रनृत्तदिव्यकन्यकः प्रवृत्तमङ्गलक्रमः प्रकृष्टसेवकव्रजः प्रहृष्टभक्तमण्डलः मुदे ममास्तु सन्ततं त्वदीयरत्नमण्डपः प्रवेशनिर्गमाकुलैः स्वकृत्य रक्तमानसैः बहिः स्थितामरावली विधीयमानभक्तिभिः विचित्रवस्त्रभूषणैरुपेतमङ्गनाजनैः सदा करोतु मङ्गलं ममेह रत्नमण्डपम् सुवर्णरत्नभूषितैर्विचित्रवस्त्रधारिभिः गृहीतहेमयष्टिभिर्निरुद्ध सर्वदैवतैः असङ्ख्यसुन्दरीजनैः पुरस्थितैरधिष्ठितः मदीयमेतु मानसं त्वदीयतुङ्गतोरणः इन्द्रादींश्च दिगीश्वरान् सह परिवारानथो सायुधान् योषिद्रूपधरान् स्वदिक्षु निहितान् सञ्चिन्त्य हृत्पङ्कजे शङ्खं श्रीवसुधारया वसुमतीयुक्तं च पद्मं स्मरन् कामन्नौमिरतिप्रियं सहचरं प्रीत्या वसन्तं भजे गायन्तीः कलवीणयाति मधुरं हुङ्कारमातन्वतीः द्वाराभ्यासकृतस्थितिरिह सरस्वत्यादिकाः पूजयन् द्वारे नौमि मदोन्मदं सुरगणाधीशं मदेनोन्मदां मातङ्गीमसिताम्बरां परिलसन्मुक्ता विभूषां भजे कस्तूरिका श्यामलकोमलाङ्गीं कादम्बरीपानमदालसाङ्गीं वामस्तनालिङ्गितरत्नवीणां मातङ्गकन्यां मनसा स्मरामि विकीर्णचिकुरोत्करे विगलिताम्बराडम्बरे मदाकुलितलोचने विमलभूषणोद्भासिनी तिरस्करिणि तावकञ्चरणपङ्कजं चिन्तयन् करोमि पशुमण्डलीम् अलिकमोहदुग्धाशयाम् प्रमत्तवारुणीरसैर्विघूर्णमानलोचनाः प्रचण्डदैत्यसूदनाः प्रविष्टभक्तमानसाः उपोढकज्जलच्छविच्छटा विराजिविग्रहाः कपालशूलधारिणीस्तुवे त्वदीयदूतिकाः स्फूर्जन्नव्ययवाङ्कुरोपलसिता भोगैः पुरस्थापितैः दीपोद्भासि शरावशोभितमुखैः कुम्भैर्नवैः शोभिना स्वर्णाबद्धविचित्ररत्नपटली चञ्चत्कपाटश्रिया युक्तं द्वारचतुष्टयेन गिरिजे वन्दे मणिमन्दिरम् आस्तीर्णारुणकम्बलासनयुतं
पुष्पोपहारान्वितम् दीप्तानेकमणिप्रदीपसुभगम् राजद्वितानोत्तमम् धूपोद्गारिसुगन्धिसम्भ्रममिलद्भृङ्गावलीगुञ्जितम् कल्याणं वितनोतु मे नवरतम् श्रीमण्डपाभ्यन्तरम् कनकरचिते पञ्चप्रेतासनेन विराजिते मणिगणचिते रक्तश्वेताम्बरास्तरणोत्तमे कुसुमसुरभौतल्पे दिव्योपधानसुखावहे हृदयकमले प्रादुर्भूताम् भजे परदेवताम् सर्वाङ्गस्थितिरम्यरूपरुचिराम् प्रातः समभ्युत्थिताम् जृम्भामञ्जुमुखाम्बुजाम् मधुमदव्याघूर्णदक्षित्रयाम् सेवायातसमस्तसन्निधिसखीः सम्मानयन्तीन्द्रिशा सम्पश्यन् परदेवताम् परमहो मन्ये कृतार्थञ्जनुः उच्चैस्तोरणवर्तिवाद्यनिवहध्वाने समुजृम्भिते भक्तैर्भूमिविलग्नमौलिभिरलम् दण्डप्रणामे कृते नानारत्नसमूहनद्धकनकस्थाली समुद्भासिताम् प्रातस्ते परिकल्पयामि गिरिजे नीराजनामुज्ज्वलाम् आद्यन्ते परिकल्पयामि पदयोः अर्घ्यं तथा हस्तयोः सौधीभिर्मधुपर्कमम्बमधुरम् धाराभिरास्वादय तोयेनाचमनं विधेहि शुचिना गाङ्गेन मत्कल्पितम् साष्टाङ्गं प्रणिपातमीशदयिते दृष्ट्या कृतार्थी कुरु मातः पश्य मुखाम्बुजं सुविमले दत्ते मया दर्पणे देवि स्वीकुरु दन्तधावनमिदं गङ्गाजलेनान्वितम् सुप्रक्षालितमाननं विरचयन् स्निग्धाम्बरप्रोञ्छनम् द्रागङ्गीकुरु तत्त्वमम्बमधुरम् ताम्बूलमास्वादय निधेहि मणिपादुकोपरि पदाम्बुजं मज्जनालयं व्रजशनैः सखीकृतकराम्बुजालम्बनम् महेशि करुणानिधे तव दृगन्तपातोत्सुकान् विलोकयमनागमून् उभयसंस्थितान् दैवतान् हेमरत्नवर्णेन वेष्टितम् विस्तृतारुणवितानशोभितम् सज्ज सर्वपरिचारिकाजनम् पश्य मज्जनगृहं मनोमव कनककलशजालस्फाटिकस्नानपीठाद्युपकरणविशालम् गन्धमत्तालिमालम् स्फुरदरुणवितानम् मञ्जुगन्धर्वगानम् परमशिवमहेले मज्जनागारमेहि तीनोत्तुङ्गपयोधराः परिलसत्सम्पूर्णचन्द्राननाः रत्नस्वर्णविनिर्मिताः परिलसत्सूक्ष्माम्बरप्रावृताः हेमस्नानघटीस्तथा मृदुपटीः उद्वर्तनं कौसुमम् तैलं कङ्कतिकाङ्करेषु दधतीः वन्देऽम्बते दासिकाः तत्र स्फाटिकपीठमेत्यशनकैः
उत्तारितालङ्कृतिः नीचैरुज्झितकञ्चुकोपरिहिता रक्तोत्तरीयाम्बरा वेणीबन्धमपास्य कङ्कतिकया केशप्रसादं मनाक् कुर्वाणा परदेवता भगवती चित्ते मम द्योतताम् अभ्यङ्गङ्गिरिजे गृहाण मृदुना तैलेन सम्पादितं काश्मीरैरगरुद्रवैर्मलयजैः उद्वर्तनं कारय गीते किन्नरकामिनीभिरभितो वाद्ये मुदा वादिते नृत्यन्तीमिह पश्य देवि पुरतः दिव्याङ्गनामण्डलीम् कृतपरिकरबन्धाः तुङ्गपीनस्तनाढ्याः मणिनिवहनिबद्धाः हेमकुम्भीर्दधानाः सुरभिसलिलनिर्यद्गन्धलुब्धालिमालाः सविनयमुपतस्थुः सर्वतः स्नानदास्यः उद्गन्धैरगरुद्रवैः सुरभिणा कस्तूरिकावारिणा स्फूर्जत्सौरभयक्षकर्दमजलैः काश्मीरनीरैरपि पुष्पाम्भोभिरशेषतीर्थसलिलैः कर्पूरपाथोभरैः स्नानन्ते परिकल्पयामि गिरिजे भक्त्या तदङ्गीकुरु प्रत्यङ्गं परिमार्जयामि शुचिना वस्त्रेण सम्प्रोञ्छनं कुर्वे केशकलापमायततरं धूपोत्तमैर्धूपितम् आलीवृन्दविनिर्मितां यवनिकामास्थाप्य रत्नप्रभं भक्तत्राणपरे महेश गृहिणी स्नानाम्बरं मुच्यताम् पीतन्ते परिकल्पयामि निबिडं चण्डातकञ्चण्डिके सूक्ष्मं स्निग्धमुरीकुरुष्व वसनं सिन्दूरपूरप्रभम् मुक्तारत्नविचित्रहेमरचना चारुप्रभाभास्वरन् नीलङ्कञ्चुकमर्पयामि गिरिशप्राणप्रिये सुन्दरी विलुलितचिकुरेणच्छादितां सप्रदेशे मणिनिकरविराजत्पादुकान्यस्तपादे सुललितमवलम्ब्य द्राक्सखीमंसदेशे गिरिशगृहिणी भूषा मण्डपाय प्रयाहि लसत्कनककुट्टिमस्फुरदमन्दमुक्तावली समुल्लसितकान्तिभिः कलितशक्रचापौरजे महाभरणमण्डपे निहितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठ कात्यायनी स्निग्धं कङ्कतिकामुखेन शनकैः संशोध्य केशोत्करम् सीमन्तं विरचय्य चारुविमलं सिन्दूररेखान्वितम् मुक्ताभिर्ग्रथितालकां मणिचितैः सौवर्णसूत्रैः स्फुटम् प्रान्ते मौक्तिकगुच्छकोपलतिकां ग्रथ्नामि वेणीमिमाम् विलम्बिवेणी भुजगोत्तमाङ्गस्फुरन्मणिभ्रान्तिमुपानयन्तम् स्वरोचिषोल्लासितकेशपाशं महेशी चूडामणिमर्पयामि
त्वामाश्रयद्भिः कबरीतमिस्रैः बन्दीकृतन्द्रागिव भानुबिम्बम् मृडानि चूडामणिमादधानं वन्दामहे तावकमुत्तमाङ्गम् स्वमध्यनद्धहाटकस्फुरन्मणिप्रभाकुलं विलम्बिमौक्तिकच्छटा विराजितं समन्ततः निबद्धलक्षचक्षुषा भवेन भूरिभावितं समर्पयामि भास्वरं भवानि फालभूषणम् मीनाम्भोरुहखञ्जरीटसुषमा विस्तारविस्मारके कुर्वाणे किल कामवैरिमनसः कन्दर्पबाणप्रभाम् माध्वीपानमदारुणेति चपले दीर्घे दृगम्भोरुहे देवि स्वर्णशलाकयोर्जितमिदं दिव्याञ्जनन्दीयताम् मध्यस्थारुणरत्नकान्तिरुचिरां मुक्तामुखोद्भासितां दैवाद्भार्गवजीवमध्यगरवेर्लक्ष्मीमधः कुर्वतीम् उत्सिक्ताधरबिम्बकान्तिविसरैः भौमीभवन्मौक्तिकाम् मद्दत्तामुररीकुरुष्व गिरिजेनासा विभूषामिमाम् उडुकृतपरिवेशस्पर्धया शीतभानोः इव विरचितदेहद्वन्द्वमादित्यबिम्बम् अरुणमणिसमुद्यत्प्रान्तविभ्राजिमुक्तम् श्रवसि परिनिधेहि स्वर्णताटङ्कयुग्मम् मरकतवरपद्मरागहीरोत्थितगुलिकात्रितयावनद्धमध्यम् विततविमलमौक्तिकञ्च कण्ठाभरणमिदं गिरिजे समर्पयामि नानादेशसमुत्थितैर्मणिगणप्रोद्यत्प्रभामण्डलव्याप्तैराभरणैर्विराजितगलां मुक्ताच्छटालङ्कृताम् मध्यस्थारुणरत्नकान्तिरुचिरां प्रान्तस्थमुक्ताफलव्रातामम्बचतुष्किकां परशिवे वक्षस्थले स्थापय अन्योन्यं प्लावयन्ती सततपरिचलत्कान्तिकल्लोलजालैः कुर्वाणामज्जदन्तःकरणविमलतां शोभितेव त्रिवेणी मुक्ताभिः पद्मरागैः मरकतमणिभिर्निर्मिता दीप्यमानैः नित्यं हारत्रयीते परशिवरसिके चेतसि द्योततान्नः करसरसि जनाले विस्फुरत्कान्तिजाले विलसदमलशोभे चञ्चदीशाक्षिलोभे विविधमणिमयूखोद्भासितं देवि दुर्गे कनककटकयुग्मं बाहुयुग्मे निधेहि व्यालम्बमानसितपट्टकगुच्छशोभिस्फूर्जन्मणिघटितहारविरोचमानं मातर्महेशमहिले तव बाहुमूले केयूरकद्वयमिदं विनिवेशयामि विततनिजमयूखैः निर्मितामिन्द्रनीलैः विजितकमलनालालीनमत्तालिमालाम् मणिगणखचिताभ्यां कङ्कणाभ्यामुपेतां
कलयवलयराजीं हस्तमूले महेशी नीलपट्टमृदुगुच्छशोभिता बद्धनैकमणिजालमञ्जुलाम् अर्पयामि वलयात् पुरःसरे विस्फुरत् कनकतैत्रपालिकाम् आलवालमिव पुष्पधन्वना बालविद्रुमलतासु निर्मितम् अङ्गुलीषु विनिधीयतां शनैः अङ्गुलीयकमिदं मदर्पितम् विजितहरमनोभूमत्तमातङ्गकुम्भस्थलविलुलितकूजत्किङ्किणीजालतुल्याम् अविरतकलनादैः ईशचेतो हरन्तीं विविधमणिनिबद्धां मेखलामर्पयामि व्यालम्बमानवरमौक्तिकगुच्छशोभि बिभ्राजिहाटकपुटद्वयरोचमानम् हेम्ना विनिर्मितमनेकमणिप्रबन्धम् नीवीनिबन्धनगुणं विनिवेदयामि विनिहितनवलाक्षा पङ्कबालातपौघे मरकतमणिराजी मञ्जुमञ्जीरघोषे अरुणमणिसमुद्यत्कान्तिधारा विचित्रः तव चरणसरोजे हंसकः प्रीतिमेतु निबद्धशितिपट्टकप्रवरगुच्छसंशोभितां कलक्वणितमञ्जुलां गिरिशचित्तसम्मोहिनीम् अमन्दमणिमण्डली विमलकान्तिकिम्मीरितां निधेहि पदपङ्कजे कनकघुङ्घुरूमम्बिके विस्फुरत्सहजरागरञ्जिते शिञ्जितेन कलितां सखीजनैः पद्मरागमणिनूपुरद्वयीम् अर्पयामि तव पादपङ्कजे पदाम्बुजमुपासितुं परिगतेन शीतांशुना कृतान्तनुपरम्परामिव दिनान्तरागारुणाम् महेशि नवयावकद्रवभरेण शोणीकृताम् नमामि नखमण्डलीं चरणपङ्कजस्थान्तव आरक्तश्वेतपीतस्फुरदुरुकुसुमैश्चित्रितां पट्टसूत्रैः देवस्त्रीभिः प्रयत्नात् अगरुसमुदितैः धूपितान् दिव्यधूपैः उद्यद्गन्धान्धपुष्पन्धयनिवह समारब्धझाङ्कारगीताम् चञ्चत्कल्हारमालां परशिवरसिके कण्ठपीठेऽर्पयामि गृहाण परमामृतं कनकपात्रसंस्थापितं समर्पय मुखाम्बुजे विमलवीटिकामम्बिके विलोकय मुखाम्बुजं मुकुरमण्डले निर्मले निधेहि मणिपादुकोपरिपदाम्बुजं सुन्दरी आलम्ब्य स्वसखीं करेण शनकैः सिंहासनादुत्थिता कूजन्मन्दमरालमञ्जुलगतिप्रोल्लासि भूषाम्बरा आनन्दप्रतिपादकैरुपनिषद्वाक्यैस्तुता वेधसा मच्चित्ते स्थिरतामुपैतु गिरिजा
यान्ति सभामण्डपम् चलन्त्यामम्बायां प्रचलति समस्ते परिजने सवेगं संयाते कनकलतिकालङ्कृतिभरे समन्तादुत्तालस्फुरितपदसम्पातजनितैः झणत्कारैस्तारैः झणझणितमासीन्मणिगृहम् चञ्चद्वेत्रकराभिरङ्गविलसद्भूषाम्बराभिः पुरो यान्तीभिः परिचारिकाभिरमरव्राते समुत्सारिते रुद्धे निर्जरसुन्दरीभिरभितः कक्षान्तरे निर्गतम् वन्दे नन्दितशम्भुनिर्मलचिदानन्दैकरूपं महः वेधाः पादतले पतत्ययमसौ विष्णुर्नमत्यग्रतः शम्भुर्देहि दृगञ्चलं सुरपतिं दूरस्थमालोकय इत्येवं परिचारिकाभिरुदिते सम्माननां कुर्वती दृग्द्वन्द्वेन यथोचितं भगवती भूयाद्विभूत्यै मम मन्दञ्चारणसुन्दरीभिरभितो यान्तीभिरुत्कण्ठया नामोच्चारणपूर्वकं प्रतिदिशं प्रत्येकमावेदितान् वेगादक्षिपथं गतान् सुरगणान् आलोकयन्ती शनैः दित्सन्ती चरणाम्बुजं पथि जगत् पायान्महेशप्रिया अग्रे केचन पार्श्वयोः कतिपये पृष्ठे परे प्रस्थिताः आकाशे समवस्थिताः कतिपये दिक्षु स्थिताश्चापरे सम्मर्दं शनकैरपास्य पुरतः दण्डप्रणामान् मुहुः कुर्वाणाः कतिचित्सुरा गिरिसुते दृक्पातमिच्छन्ति ते अग्रे गायति किन्नरी कलपदं गन्धर्वकान्ताः शनैः आतोद्यानि च वादयन्ति मधुरं सव्यापसव्यस्थिताः कूजन्नूपुरनादमञ्जुपुरतः नृत्यन्ति दिव्याङ्गनाः गच्छन्तः परितस्तुवन्ति निगमस्तुत्या विरिञ्च्यादयः कस्मैचित् सुचिरादुपासितमहामन्त्रौघसिद्धिं क्रमात् एकस्मै भवनिस्पृहाय परमानन्दस्वरूपाङ्गतिम् अन्यस्मै विषयानुरक्तमनसे दीनाय दुःखापहं द्रव्यं द्वारसमाश्रिताय ददतीं वन्दामहे सुन्दरीम् नम्रीभूय कृताञ्जलिप्रकटितप्रेमप्रसन्नानने मन्दं गच्छति सन्निधौ सविनयात् सोत्कण्ठमोघत्रये नानामन्त्रगणं तदर्थमखिलं तत्साधनं तत्फलं व्याचक्षाणमुदग्रकान्तिकलये यत्किञ्चिदाद्यं महः तव दहनसदृक्षैः ईक्षणैरेव चक्षुः निखिलपशुजनानां भीषयद्भीषणास्यम्
कृतवसति परेश प्रेयसि द्वारि नित्यं शरभमिथुनमुच्चैः भक्तियुक्तो नतोऽस्मि कल्पान्ते सहसैकदा समुदितानेकार्कतुल्यप्रभां रत्नस्तम्भनिबद्धकाञ्चनगुणस्फूर्जद्वितानोत्तमां कर्पूरागरुगर्भवर्तिकलिका प्राप्तप्रदीपावलीं श्रीचक्राकृतिमुल्लसन्मणिगणां वन्दामहे वेदिकाम् स्वस्थानस्थितदेवता गणवृते बिन्दौ मुदा स्थापितं नानारत्नविराजिहेमविलसत्कान्तिच्छटादुर्दिनं चञ्चत्कौसुमतूलिकासनयुतं कामेश्वराधिष्ठितं नित्यानन्दनिदानमम्ब सततं वन्दे च सिंहासनम् वदद्भिरभितो मुदा जय जयेति वृन्दारकैः कृताञ्जलिपरम्परा विदधति कृतार्थादृशा अमन्दमणिमण्डलीखचितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठदाक्षायणी कर्पूरादिकवस्तुजातमखिलं सौवर्णभृङ्गारकं ताम्बूलस्य करण्डकं मणिमयं चैलाञ्चलं दर्पणम् विस्फूर्जन्मणिपादुके च दधतीः सिंहासनस्याभितः तिष्ठन्तीः परिचारिकास्तव सदा वन्दामहे सुन्दरी त्वदमलवपुरुद्यत्कान्तिकल्लोलजालैः स्फुटमिव दधतीभिः बाहुविक्षेपलीलां मुहुरपि च विधूते चामरग्राहिणीभिः सितकरकरशुभ्रे चामरे चालयामि प्रान्तस्फुरद्विमलमौक्तिकगुच्छजालं चञ्चन्महामणिविचित्रितहेमदण्डम् उद्यत्सहस्रकरमण्डलचारुहेमच्छत्रं महेशमहिले विनिवेशयामि उद्यत्तावकदेहकान्तिपटली सिन्दूरपूरप्रभाशोणीभूतमुदग्रलोहितमणिच्छेदानुकारिच्छवी दूरादादरनिर्मिताञ्जलिपुटैः आलोक्यमानं सुरव्यूहैः काञ्चनमातपत्रमतुलं वन्दामहे सुन्दरम् सन्तुष्टां परमामृतेन विलसत्कामेश्वराङ्कस्थितां पुष्पौघैरभिपूजितां भगवतीं त्वां वन्दमानामुदा स्फूर्जत्तावकदेहरश्मिकलना प्राप्तस्वरूपाभिदाः श्रीचक्रावरणस्थिताः सविनयं वन्दामहे देवताः आधारशक्त्यादिकमाकलय्य मध्ये समस्ताधिकयोगिनीं च मित्रेशनाथादिकमत्र नाथ चतुष्टयं शैलसुतेन तोऽस्मि त्रिपुरासुधार्णवासनम् आरभ्य त्रिपुरमालिनी यावत् आवरणाष्टकसंस्थितं
आसनषट्कन्नमामि परमेशी ईशाने गणपं स्मरामि विरचद्विघ्नान्धकारच्छिदम् वायव्ये वटुकञ्चकज्जलरुचिं व्यालोपवीतान्वितम् नैऋत्ये महिषासुरप्रमथिनीं दुर्गाञ्च सम्पूजयन् आग्नेयेऽखिलभक्तरक्षणपरं क्षेत्राधिनाथं भजे उड्यानजालन्धरकामरूपपीठानिमान् पूर्णगिरिप्रसक्तान् त्रिकोणदक्षाग्रिमसव्यभागमध्यस्थितान् सिद्धिकरान् नमामि लोकेशः पृथिवीपतिर्निगदितो विष्णुर्जलानां प्रभुः तेजोनाथ उमापतिश्च मरुतामीशस्तथा चेश्वरः आकाशाधिपतिः सदाशिव इति प्रेताभिधामागतान् एतांश्चक्रबहिस्थितान् सुरगणान् वन्दामहे सादरम् तारानाथकलाप्रवेशनिगमव्याजाद्गता सुप्रथम् त्रैलोक्ये तिथिषु प्रवर्तितकलाकाष्ठादिकालक्रमम् रत्नालङ्कृतिचित्रवस्त्रललितं कामेश्वरीपूर्वकम् नित्याषोडशकन्नमामि लसितं चक्रात्मनोरन्तरे हृदि भावितदैवतं प्रयत्नाभ्युपदेशानुगृहीतभक्तसङ्घम् स्वगुरुक्रमसंज्ञचक्रराजस्थितमोघत्रयमानतोऽस्मि मूर्ध्ना हृदयमथ शिरः शिखाखिलाद्ये कवचमथो नयनत्रयञ्च देवी मुनिजनपरिचिन्तितं तथास्त्रं स्फुरतु सदा हृदये षडङ्गमेतत् त्रैलोक्यमोहनमिति प्रथिते तु चक्रे चञ्चद्विभूषणगणत्रिपुराधिवासे रेखात्रये स्थितवतीरणिमादिसिद्धिः मुद्रा नमामि सततं प्रकटाभिधास्ताः सर्वाशा परिपूरके वसुदलद्वन्द्वेन विभ्राजिते विस्फूर्जत्रिपुरेश्वरी निवसतौ चक्रे स्थिता नित्यशः कामाकर्षणिकादयो मणिगणभ्राजिष्णुदिव्याम्बराः योगिन्यः प्रदिशन्तु काङ्क्षितफलं विख्यातगुप्ताभिधाः महेशि वसुभिर्दलैः लसति सर्वसंक्षोभणे विभूषणगणस्फुरत्रिपुरसुन्दरी सद्मनी अनङ्गकुसुमादयो विविधभूषणोद्भासिताः दिशन्तु मम काङ्क्षितं तनुतराश्च गुप्ताभिधाः लसद्युगदशारके स्फुरति सर्वसौभाग्यदे शुभाभरणभूषितत्रिपुरवासिनी मन्दिरे स्थिता दधतु मङ्गलं सुभग सर्वसंक्षोभिणी मुखाः सकलसिद्धयो विदितसम्प्रदायाभिधाः बहिर्दशारे सर्वार्थसाधके त्रिपुराश्रयाः कुलकौलाभिधाः पान्तु
सर्वसिद्धिप्रदायिकाः अन्तःशोभिदशारकेति ललिते सर्वादिरक्षाकरे मालिन्या त्रिपुराद्यया विरचिता वासे स्थितन्नित्यशः नानारत्नविभूषणं मणिगणभ्राजिष्णुदिव्याम्बरं सर्वज्ञादिकशक्तिवृन्दमनिशं वन्दे निगर्भाभिधम् सर्वरोगहरेष्टारे त्रिपुरासिद्धयान्विते रहस्ययोगिनीर्नित्यं वशिन्याद्या नमाम्यहम् चूताशोकविकासिकेतकरजः प्रोद्भासि नीलाम्बुजप्रस्फूर्जन्नवमल्लिकासमुदितैः पुष्पैः शरान्निर्मितान् रम्यं पुष्पशरासनं सुललितं पाशं तथा चाङ्कुशं वन्दे तावकमायुधं परशिवे चक्रान्तराले स्थितम् त्रिकोण उदितप्रभे जगति सर्वसिद्धिप्रदे युते त्रिपुरयाम्बया स्थितवती च कामेश्वरी तनोतु मम मङ्गलं सकलशर्मवज्रेश्वरी करोतु भगमालिनी स्फुरतु मामके चेतसि सर्वानन्दमये समस्तजगताम् आकाङ्क्षिते बैन्दवे भैरव्या त्रिपुराद्यया विरचिता वासे स्थिता सुन्दरी आनन्दोल्लसिते क्षणा मणिगणभ्राजिष्णुभूषाम्बरा विस्फूर्जद्वदना परा पररहः सा पातु मां योगिनी उल्लसत्कनककान्तिभासुरं सौरभस्फुरणवासिताम्बरं दूरतः परिहृतं मधुव्रतैः अर्पयामि तव देवि चम्पकम् वैरमुद्धतमपास्य शम्भुना मस्तके विनिहितं कलाच्छलात् गन्धलुब्धमधुपाश्रितं सदा केतकीकुसुममर्पयामि ते चूर्णीकृतन्द्रागिव पद्मजेन त्वदाननस्पर्धिसुधांशुबिम्बं समर्पयामि स्फुटमञ्जलिस्थं विकासिजातीकुसुमोत्करन्ते अगरुबहलधूपाजस्रसौरभ्यरम्यां मरकतमणिराजीराजिहारिस्रगाभाम् दिशि विदिशि विसर्पद्गन्धलुब्धालिमालां बकुलकुसुममालां कण्ठपीठेऽर्पयामि ईङ्कारोर्ध्वगबिन्दुराननमधो बिन्दुद्वयं च स्तनौ त्रैलोक्ये गुरुगम्यमेतदखिलं हार्दं च रेखात्मकम् इत्थं कामकलात्मिकां भगवतीम् अन्तः समाराधयन् आनन्दाम्बुधिमज्जने प्रलभताम् आनन्दथुं सज्जनः धूपन्ते गरुसम्भवं भगवति प्रोल्लासि गन्धोद्धुरम् दीपं चैव निवेदयामि महसा हार्दान्धकारच्छिदम् रत्नस्वर्णविनिर्मितेषु परितः पात्रेषु संस्थापितं
नैवेद्यं विनिवेदयामि परमानन्दात्मिके सुन्दरी जातीकोरकतुल्यमोदनमिदं सौवर्णपात्रे स्थितं शुद्धान्नं शुचिमुद्गमाशचणकोद्धूतास्तथा सूपकाः प्राज्यं माहिषमाज्यमुत्तममिदं हैयङ्गवीनं पृथक् पात्रेषु प्रतिपादितं परशिवे तत्सर्वमङ्गीकुरु शिम्बीसूरणशाकबिम्बबृहती कूष्माण्डकोशातकी वृन्ताकानि पटोलकानि मृदुना संसाधितान्यग्निना सम्पन्नानि च वेसवारविसरैः दिव्यानि भक्त्या कृतान्यग्रे ते विनिवेदयामि गिरिजे सौवर्णपात्रव्रजे निम्बूकार्द्रकचूतकन्दकदलीकोशातकी कर्कटी धात्री बिल्वकरीरकैर्विरचितान्यानन्दचिद्विग्रहे राजीभिः कटुतैलसैन्धवहरिद्राभिस्थितान्यातपे सन्धानानि निवेदयामि गिरिजे भूरि प्रकाराणि ते सितयाञ्चितलड्डुकव्रजान् मृदुपूपान् मृदुलाश्च पूरिकाः परमान्नमिदं च पार्वती प्रणयेन प्रतिपादयामि ते दुग्धमेतदनले सुसाधितं चन्द्रमण्डलनिभं तथा दधि फाणितं शिखरिणीं सितासितां सर्वमम्ब विनिवेदयामि ते अग्रे ते विनिवेद्य सर्वममितन्नैवेद्यमङ्गीकृतं ज्ञात्वा तत्त्वचतुष्टयं प्रथमतः मन्ये सुतृप्तान्ततः देवीं त्वां परिशिष्टमम्बकनकामत्रेषु संस्थापितं शक्तिभ्यः समुपाहरामि सकलं देवेशि शम्भुप्रिये वामेन स्वर्णपात्रीम् अनुपमपरमान्नेन पूर्णां दधानाम् अन्येन स्वर्णदर्वीं निजजनहृदयाभीष्टदां धारयन्तीं सिन्दूरारक्तवस्त्रां विविधमणिलसद्भूषणां मेचकाङ्गीं तिष्ठन्तीमग्रतस्ते मधुमदमुदितामन्नपूर्णान्नमामि पङ्क्त्योपविष्टान् परितस्तु चक्रं शक्त्या स्वयालिङ्गितवामभागान् सर्वोपचारैः परिपूज्य भक्त्या तवाम्बिके पारिषदान्नमामि परमामृतमत्तसुन्दरी गणमध्यस्थितमर्कभासुरं परमामृतघूर्णिते क्षणं किमपि ज्योतिरुपास्महे परम् दृश्यते तव मुखाम्बुजं शिवे श्रूयते स्फुटमनाहतध्वनिः अर्चने तव गिरामगोचरे न प्रयाति विषयान्तरं मनः त्वन्मुखाम्बुजविलोकनोल्लसत्प्रेमनिश्चलविलोचनद्वयीम् उन्मनीमुपगतां सभामिमां
भावयामि परमेशितावकीम्। चक्षुः पश्यतु नेह किञ्चन परं घ्राणन्न वा जिघ्रतु श्रोत्रं हन्त शृणोतु न त्वगपि न स्पर्शं समालम्बताम्। जिह्वा वेत्तु न वा रसं मम परं युष्मत्स्वरूपामृते नित्यानन्दविघूर्णमाननयने नित्यं मनोमज्जतु। यस्त्वां पश्यति पार्वती प्रतिदिनं ध्यानेन तेजोमयीं मन्ये सुन्दरि तत्त्वमेतदखिलं वेदेषु निष्ठाङ्गतम्। यस्तस्मिन् समये तवार्चनविधावानन्दसान्द्राशयः यातोऽहं तदभिन्नतां परशिवे सोऽयं प्रसादस्तव। गणाधिनाथं वटुकं च योगिनीः क्षेत्राधिनाथं च विदिक्चतुष्टये सर्वोपचारैः परिपूज्य भक्तितः निवेदयामो बलिमुक्तयुक्तिभिः। वीणामुपान्ते खलु वादयन्त्यै निवेद्य शेषं खलु शेषिकायै सौवर्णभृङ्गारविनिर्गतेन जलेन शुद्धा च मनं विधेहि। ताम्बूलं विनिवेदयामि विलसत्कर्पूरकस्तूरिका जातीपूगलवङ्गचूर्णखदिरैः भक्त्या समुल्लासितम्। स्फूर्जद्रत्नसमुद्गकप्रणिहितं सौवर्णपात्रे स्थितैः दीपैरुज्ज्वलमन्नचूर्णरचितैः आरार्तिकं गृह्यताम्। काचिद्गायति किन्नरी कलपदं वाद्यं दधानोर्वशी रम्भा नृत्यति केलिमञ्जुलपदं मातः पुरस्तात्तव। कृत्यं प्रोज्झ्य सुरस्त्रियो मधुमदौ व्याघूर्णमाने क्षणं नित्यानन्दसुधाम्बुधिं तव मुखं पश्यन्ति हृष्यन्ति च। ताम्बूलोद्भासि वक्त्रैः त्वदमलवदनालोकनोल्लासि नेत्रैः चक्रस्थैः शक्तिसङ्घैः परिहृतविषयासङ्गमाकर्ण्यमानम्। गीतज्ञाभिः प्रकामं मधुरसमधुरं वादितं किन्नरीभिः वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतोः। अर्चाविधौ ज्ञानलवोऽपि दूरे दूरे तदा पादकवस्तु जातं प्रदक्षिणीकृत्य ततोऽर्चनन्ते पञ्चोपचारात्मकमर्पयामि। यथेप्सितमनोगतप्रकटितोपचारार्चितां निजावरणदेवता गणवृतां सुरेशस्थितां कृताञ्जलिपुटो मुहुः कलितभूमिरष्टाङ्गकैः नमामि भगवत्यहं त्रिपुरसुन्दरि त्राहि माम्। विज्ञप्तिरवधेहि मे सुमहता यत्नेन ते सन्निधिं प्राप्तं मामिह कान्दिशीकमधुना मातर्न दूरीकुरु। चित्तं त्वत्पदभावने व्यभिचरेत् दृग्वाक् च मे जातु चेत्
तत्सौम्ये स्वगुणैर्बधान न यथा भूयो विनिर्गच्छति। क्वाहं मन्दमतिः क्व चेदमखिलैः एकान्तभक्तैस्तुतं ध्यातं देवि तथापि ते स्वमनसा श्रीपादुकापूजनम्। कादाचित् कमदीयचिन्तनविधौ सन्तुष्टया शर्मदं स्तोत्रं देवतया तया प्रकटितं मन्ये मदीयानने। नित्यार्चनमिदं चित्ते भाव्यमानं सदा मया निबद्धं विविधैः पद्यैः अनुगृह्णातु सुन्दरी। इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ त्रिपुरसुन्दरीमानसपूजास्तोत्रं सम्पूर्णम्।